श्रीमद्भ्यः गुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। यत्कृपा लेशमात्रेण वयमीदृशीम् उन्नतिं गताः तेभ्यः श्री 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 शंकर विजयेन्द्र सरस्वती स्वामी चरणानां पादारविन्दाभ्यां नमः। महतः प्रमोदस्य अयम् अवसरः श्रीचरणानाम् अनुग्रह भाषणेनैव इदं सम्मेलनम् आरब्धं भवति। विशेषतः अस्माकं भारतदेशे विद्यमानानाम् अनादि निधीनां वेदानां परिरक्षणार्थं उज्जयिन्यां वेदविद्याप्रतिष्ठानमिति संस्था संस्थापिता वर्तते। दृष्ट्या समागताः अस्माकं विरूपाक्षजड्डीपालमहाभागाः निदेशकत्वेन तेषामेव मार्गदर्शने मन्त्रिणां प्रोद्बलेन प्रायः चतुर्षु दिक्षु अनेके वेद पाठशालाः वैदिकसंस्थाः समायोजिताः सन्ति। ते च अहर्निशं सेवामहे। अनेन अत्यन्तं प्रेरिताः भवन्ति। निद्रामप्यस्य भूयो ह्यनलसमनसो नैव सम्भावयामि। एकवारम् उज्जयिनीं गच्छन्तु। तेषां कार्यप्रणालीं पश्यामः चेत् कदा निद्रान्ति किं खादन्ति तु वयं न जानीमः। सर्वदा वेदविद्यानां रक्षणमेव कर्तव्यं। तदर्थम् अनेके प्रयासाः क्रियन्ते। विशेषतः वेदविदुषां तत्र सम्मानादिकं तेषां कृते वृत्तिप्रदानं कथं भवेदिति तेषां मनीषा भवति। तत्र विशेषतः संस्कृतस्य बोर्ड् एकं भवति माध्यमिकविद्यास्तरे। तत्रापि एते सन्नद्धाः भवन्ति। अस्माकं ये छात्राः भवन्ति वेदविद्याम् अभ्यस्यन्ति तेषां कृते आधुनिकपद्धत्यापि किञ्चित् योगदानं भवति इति कृत्वा तत्र इंटरमीडिएट अथवा तत्र 10th मेट्रिक् एतमपि तैः बहु प्रयासेन क्रियते। अत्र च तेषां प्रयासः प्रशंसनीयो भवति। विशेषतः एतेषां तत्र कार्यकाले क्षेत्रीयवेदसम्मेलनानि अनेकानि निरूढानि सन्ति। अत्रापि प्रायः भिन्नभिन्नराज्येषु क्षेत्रीयसम्मेलनानि कृतानि सन्ति। ऐषमः अस्माकं तत्र तिरुपतिनगरे वेदविश्वविद्यालये अयं कार्यक्रमो भवतु इति शिवसङ्कल्पः कृतः तत्र भवद्भिः। तदर्थमेव सद्यः अस्माकं कुलपतयः भवन्ति आचार्य राणी सदाशिवमूर्तिमहोदयाः अङ्गीकृतवन्तः अत्र अयं कार्यक्रमः भवतु इति। यद्यपि तत्र अधुना तु अतीव आतपो भवति तथापि अत्यन्तं शीतलवातावरणे इदं सम्मेलनं कर्तुम् एते प्रयतन्ते इति महतः प्रमोदस्य विषयः। वेदस्य प्रायः ऋग्वेदस्य शाखाद्वयम् अधुना उपलभ्यते। सामवेदस्यापि नारायणं कौतुमशाखा इति। अनन्तरं यजुर्वेदस्य अस्माकं तैत्तिरीयसंहिता वर्तते एव। अथर्ववेदस्य चतुस्रः शाखाः सन्ति। अथर्ववेदस्य पिप्पलादशाखा तत्र शौनकशाखा इति शाखाद्वयं वर्तते। एताः सर्वाः अपि शाखाः अधुना जीवन्त्याः सन्ति। उज्जीवमानाः इमाः शाखाः परिरक्षितुम् अस्माकं विश्वविद्यालयेन बहोः कालात् पूर्वम् अनेके विद्वांसः अनेकान् विदुषः आहूय तेषां ध्वनिमुद्राङ्कनं कृतं वर्तते। तत्तु टीटीडी द्वारा तत्तु परिरक्षितं भवति। अस्माकं पवनकुमारः एतादृशाः अत्र कार्याणि कुर्वन्तः सन्ति। तेषां मार्गदर्शने तत्तु कदाचित् अन्तर्जालेपि भवेयुः इति मनीषा। अत्रान्तरे दृष्ट्या अस्माकं विश्वविद्यालयस्य वेदमु.IRT इति सत्यसाई वेदविद्याप्रतिष्ठानस्य एका परियोजना आगता वर्तते। अधुना वेब्सैट् मध्ये वर्तते। यदि तेषाम् अनुग्रहो भवति चेत् एतेषामपि वर्चुवल् यूनिवर्सिटी अस्माभिः स्थापयितुं शक्यते वेदविषये। वर्चुवल् द्वारा कदाचित् कः डिग्री ददाति यत् सर्वमपि वेदविद्याप्रतिष्ठानम् इदं
अमुं संकल्पं स्वीकरोति चेत् वेदानां विषये आविश्वं वर्चुवल् यूनिवर्सिटी भवेदिति मम मनीषा भवति। अयं संकल्पः अवश्यं तत् सफलो भवतु इति प्रार्थना। उच्यते किल तत्र उच्चैर्गतिर्जगति सिद्ध्यति धर्मतश्चेत् तस्य प्रमाच वचनैः कृतिकेतरैश्चेत् तेषां प्रकाशनदशा महीश्वरैश्चेत् तानन्तरेण विदान् कुर्मत्प्रणामः इति। भवन्तः सर्वेपि वेदविदः वेदपुरुषाः भवन्ति, अत्र समागताः भवन्ति। प्रायः उत्तरभारतादपि अनेके विद्वांसाः आगताः, दक्षिणभारतादपि अनेके सन्ति। एवं रूपेण परस्परविनिमयेनैव अयं कार्यक्रमः भवति। दृष्ट्या जड्डीपाल् महोदयः तादृशविशालदृक्पथाः भवन्ति। अपि च भावी दर्शनीयाः दर्शनाः भवन्ति। विशेषतः सर्वकाराः अत्यन्तम् अनुकूलाः भवन्ति। अधुना द्वारा अस्माकं भारतस्य भारतीयज्ञानपरम्परायाः विषये दत्तावधानं भवति। तस्मिन् समये तेषां मार्गदर्शने अस्माभिरपि किञ्चित् किञ्चित् करणीयं। ययं क्रतुमधीयिता तस्य तस्य ते नेष्टं भवति इति एकः मन्त्रभागः वर्तते। यदि कदाचित् एतान् वेदान् वयं पठामः चेत् तत्र अनुष्ठानानि सर्वाण्यपि कृतानीव भाति, तत्फलम् अस्माभिः लभ्यते इति। अत एव वेदाध्ययनस्य एतावन् महत्त्वं भवति इति कृत्वा सकलानां शाखानां वेदपारायणं कर्तव्यमिति धिया दिनत्रयव्यापिनी अयं सङ्गोष्ठी भवति। अत्र विद्यमानाः अस्माकं तत्र एते तारकरामशर्माः अस्य निदेशकाः भवन्ति। तेषां निदेशकत्वे सर्वेपि विद्वांसाः पारायणादिकं कुर्वन्ति। दृष्ट्या प्रथमवारम् आगताः अस्माकं कुलसचिवमहोदय भास्कररेड्डी महोदयाः, तेषामेव तत्र कार्यनिर्वहणे अयं कार्यक्रमः सफलतां गच्छेदिति अहं भावये। विशेषतः भगवतः अनुग्रहो भवति, भगवतः वेङ्कटेश्वरस्य अनुग्रहो भवति। अयं कार्यक्रमः सफलो भवति इति विश्वासेन भगवन्तं वेङ्कटाचलाधीशं प्रणम्य विरमामि। श्रियःकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।